ॐ स्तोत्रम् देवकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्कं भक्तानां वरदायकम् श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये आन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं कद्रूजाविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्विदिग्भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदश्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानां भक्तानाम् अभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये इत्थं यः पठते नित्यं ऋणविमोचनसिद्धये अन्ऋणो जायते शीघ्रं धनं विपुलमाप्नुयात् सर्वसिद्धिप्रदं नृणां सर्वैश्वर्यप्रदायकम् तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमिदं सदा इति श्रीनृसिंहपुराणे ऋणविमोचन श्रीनृसिंहस्तोत्रम् श्रीनृसिंहार्पणमस्तु। ॐ अथ श्रीऋणविमोचन नृसिंहस्तोत्रम् ध्यानम् वागीशायस्य वदने लक्ष्मीर्यस्य च वक्षसि यस्यास्ते हृदये संवित्तं नृसिंहम् अहं भजे। अथ स्तोत्रम् देवकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्कं भक्तानां वरदायकम् श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये आन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं कद्रूजाविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्विदिग्भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदश्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानां भक्तानाम् अभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये इत्थं यः पठते नित्यं ऋणविमोचनसिद्धये अन्ऋणो जायते शीघ्रं धनं विपुलमाप्नुयात् सर्वसिद्धिप्रदं नृणां सर्वैश्वर्यप्रदायकम् तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमिदं सदा इति श्रीनृसिंहपुराणे ऋणविमोचन श्रीनृसिंहस्तोत्रम् श्रीनृसिंहार्पणमस्तु।